तदिकिणतुं तदीं दीं तरितण जनुतां तरितण जनुतां तरितण जनुतां तदिताजं तानं तदिकिणतुं तदीं तदिकिणतुं तदीं तदिकिणतुं तदीं दीं तरितण जनुतां तरितण जनुतां तरितण जनुतां तदिताजं तानं तदिकिणतुं तदीं तदिकिणतुं तदीं तदिकिणतुं तदीं दीं तरितण जनुतां तरितण जनुतां तरितण जनुतां तदिताजं तानं तदिकिणतुं तदीं तदिकिणतुं तदीं तदिकिणतुं तदीं दीं तरितण जनुतां तरितण जनुतां तरितण जनुतां तदिताजं तानं तदिकिणतुं तदीं तदिकिणतुं तदीं तदिकिणतुं तदीं दीं तरितण जनुतां तरितण जनुतां तरितण जनुतां तदिताजं तानं तदिकिणतुं तदीं तदिकिणतुं तदीं तदिकिणतुं तदीं दीं तरितण जनुतां तरितण जनुतां तरितण जनुतां तदिताजं तानं तदिकिणतुं तदीं तदिकिणतुं